श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। हिरण्यवर्णां हरिणीं हिरण्यवर्णां हरिणीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां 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 चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह जातवेदो महावः जातवेदो महावः तां म आवह जातवेदः तां महावः जातवेदः तां महावः जातवेदः लक्ष्मीमनपगामिनीं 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 यस्यां हिरण्यं विन्देयम् यस्यां हिरण्यं विन्देयं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् गामश्वं पुरुषानहं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अश्वपूर्वां रथमध्याम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रबोधिनीं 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 श्रियं देवीमुपह्वये श्रियं देवीमुपह्वये श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् श्रीर्मा देवी जुषतां श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकाराम् कांसोऽस्मितां हिरण्यप्राकारां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्ताम् आर्द्रां ज्वलन्तीं तृप्ताम् आर्द्रां ज्वलन्तीं तृप्ताम् तर्पयन्तीं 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 पद्मे स्थितां पद्मवर्णाम् पद्मे स्थितां पद्मवर्णां पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियं तामिहोपह्वये श्रियं चन्द्रां प्रभासां चन्द्रां प्रभासां चन्द्रां प्रभासां यशसा ज्वलन्तीं यशसा ज्वलन्तीं यशसा ज्वलन्तीं श्रियं लोके श्रियं लोके श्रियं लोके देवजुष्टामुदारां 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 तां पद्मिनेमीं शरणम् तां पद्मिनेमीं शरणं तां पद्मिनेमीं शरणम् अहं प्रपद्ये अहं प्रपद्ये अहं प्रपद्ये अलक्ष्मीर्मे नश्यताम् अलक्ष्मीर्मे नश्यताम् अलक्ष्मीर्मे नश्यताम् त्वां वृणे त्वां वृणे त्वां वृणे आदित्यवर्णे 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 तपसोऽधिजातः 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 वनस्पतिस्तव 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 वृक्षोऽथ बिल्वः वृक्षोऽथ बिल्वः वृक्षोऽथ बिल्वः तस्य फलानि तस्य फलानि तस्य फलानि तपसानुदन्तो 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 मायान्तरायाश्च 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 बाह्या अलक्ष्मीः बाह्या अलक्ष्मीः बाह्या अलक्ष्मीः उपैतु मां देवसखः उपैतु मां देवसखः
उपैतु मां देवसखः कीर्तिश्च मणिना सह कीर्तिश्च मणिना सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे कीर्तिमृद्धिं ददातु मे कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् क्षुत्पिपासामलां ज्येष्ठाम् क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् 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 अभूतिमसमृद्धिं च अभूतिमसमृद्धिं च अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् सर्वां निर्णुद मे गृहात् सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षाम् गन्धद्वारां दुराधर्षाम् गन्धद्वारां दुराधर्षाम् नित्यपुष्टां करेशिणीं नित्यपुष्टां करेशिणीं नित्यपुष्टां करेशिणीं ईश्वरेगं सर्वभूतानाम् ईश्वरेगुं सर्वभूतानाम् ईश्वरेगुं सर्वभूतानां तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियम् मनसः काममाकूतिम् मनसः काममाकोतिम् मनसः काममाकोतिम् वाचः सत्यमशीमहि वाचः सत्यमशीमहि वाचः सत्यमशीमहि पशूनां रूपमन्नस्य पशूनां रूपमन्नस्य पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः मयि श्रीश्रयतां यशः मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता कर्दमेन प्रजा भूता कर्दमेन प्रजा भूता मयि सम्भव कर्दमा मयि सम्भव कर्दमा मयि सम्भव कर्दमा श्रियं वासय मे कुले श्रियं वासय मे कुले श्रियं वासय मे कुले मातरं पद्ममालिनीं मातरं पद्ममालिनीं मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि आपसृजन्तु स्निग्धानि आपसृजन्तु स्निग्धानि चिक्लेतव समे गृहे चिक्लेतव समे गृहे चिक्लेतव समे गृहे निच देवे मातरं निच देवीं मातरं निच देवीं मातरं श्रियं वासय मे कुले श्रियं वासय मे कुले श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिम् आर्द्रां पुष्करिणीं पुष्टिम् आर्द्रां पुष्करिणीं पुष्टिम् पिङ्गलां पद्ममालिनीं पिङ्गलां पद्ममालिनीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह जातवेदो म आवह जातवेदो म आवह आर्द्रां यः करिणीं यष्टिम् आर्द्रां यः करिणीं यष्टिम् आर्द्रां यः करिणीं यष्टिम् सुवर्णां हेममालिनीं सुवर्णां हेममालिनीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह जातवेदो म आवह जातवेदो म आवह तां म आवह जातवेदः तां म आवह जातवेदः तां म आवह जातवेदः लक्ष्मीमनपगामिनीं लक्ष्मीमनपगामिनीं
लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतम् यस्यां हिरण्यं प्रभूतम् यस्यां हिरण्यं प्रभूतम् गावो दास्योश्वान् गावो दास्योश्वान् गावो दास्योश्वान् विन्देयं पुरुषानहम् विन्देयं पुरुषानहम् विन्देयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मप्रिये पद्मिनि पद्महस्ते पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी पद्मालये पद्मदलायताक्षी पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले विश्वप्रिये विष्णुमनोनुकूले विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व त्वत्पादपद्मं मयि सन्निधत्स्व त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातश्रिय आनिर्याय श्रियै जातश्रिय आनिर्याय श्रियै जातश्रिय आनिर्याय श्रियं वयोजनितृभ्यो ददातु श्रियं वयोजनितृभ्यो ददातु श्रियं वयोजनितृभ्यो ददातु श्रियं वसाना अमृतत्वमायन् श्रियं वसाना अमृतत्वमायन् श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः सविता विदध्योन् भवन्ति सद्यः समिधामितध्योन भवन्ति सद्यः समिधामितध्योन श्रिय एवैनं श्रिय एवैनं श्रिय एवैनं तच्छ्रियमादधाति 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 सन्ततमृचावषट्कृत्यम् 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 सन्धत्तं सन्धीयते सन्धत्तं सन्धीयते सन्धत्तं सन्धीयते प्रजया पशुभिः प्रजया पशुभिः प्रजया पशुभिः य एवं वेद य एवं वेद य एवं वेद ॐ महादेव्यै च विद्महे ॐ महादेव्यै च विद्महे ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि विष्णुपत्न्यै च धीमहि विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् हरिः ॐ हरिः ॐ हरिः ॐ